ताय वै नमो नमः। भवे भवेनाति भवे भवशमां भवतुमा नमः। वामदेवाय नमो ज्येष्ठाय नमः। रुद्राय नमः कालाय नमः कल्पकर्णाय नमो बलाय नमो बलकर्णाय नमो बलाय नमो बलप्रमथनाय नमः। सर्वभूतदमनाय नमो मनोन्मनाय नमो नमः। अघोरेभ्यो तघोरेभ्यो घोरे घोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्मा त्रिपुत्रब्रह्मणो शिवो मे अस्तु सदा शिवोऽहं शिवो नाम शश्वधीतिस्ते पिता नमस्ते। अस्तु मामाहि गुंषेः निवर्तयाम्यायुखेनाध्याय प्रजननाय रास्पोखाय सुप्रजास्त्वाय सुवीर्याय विश्वानि देव सवितद्दुरितानि पराशिव चतुरं तन्नाश्वं द्यौः शान्तिरन्तरिक्षुं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्ति वनस्पतयः शान्तिऋषे देवाः शान्ति ब्रह्म शान्तिः जल छिड़क दी शान्ति ब्रह्म